ध्यानश्लोकम् अगजानन पद्मार्कं गजाननम हर्निशम् अनेकदन्तं भक्तानां एकदन्तं उपास्महे गुरवे सर्वलोकानां विषजे भवरोहिणां निदये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः पीतांबरं करविराजित शंखचक्रकौमोदगी सरसिजं करुणा समुद्रं राधा सहायं अतिसुंदर मंदहासं वातालयेसं अनिशं हृदि भावयामि। दशका 11 क्रमेण सर्गे परिवर्धमाने कदापि दिव्याप्सनकादयस्ते भवद्विलोकाय विकुंठलोकं प्रपेदिरे मारुतमन्दिरेश मनोज्ञनैश्रेयसकाननाद्यैः अनेकवापि मणिमन्दिरैश्च अनोपमं तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः भवद्दिदृक्षोन्भवनं विविक्षोन् द्वास्थौ जयस्तान् विजयोऽप्यरुन्धां तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवां दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोऽस्त्विति नेमतुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां सार्पितचारुबाहुः आनन्दयं स्तान् अभिराममूर्त्या प्रसाद्यघीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावथ पार्षदौ तौ संरम्भयोगेन भवैस्तिभिर्माहाम् उपेतमित्यात्तकृपं न्यगादीः त्वदीयभृत्यावथ कश्यपात्तौ सुरारिवीरा उदितौ दितौ द्वौ सन्ध्यासमुत्पादनकश्चेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथ अशेषलोकं रुषान्यरुन्धां निजवासनान्धौ तयोर्हिरण्याक्षमहासुरेन्द्रो रणाय दावन्ननवाप्तवैरी भवत्प्रियां क्ष्मां सलिले निमज्य चचारगर्वद् विनदन् गदावान् ततो जलेशात् सदृशं भवन्तं निशम्य बभ्रामगशेषयंस्त्वाम् गवेशयं स्वां भक्तैर्कदृश्यः सकृपा निधे त्वं निरुन्धिरोगान् मरुदालयेश सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द ॐ नमो भगवते वासुदेवाय।